श्री सूर्यस्तवराजस्तोत्रम्। ब्रह्मोवाच स्तवनं सामवेदोक्तं सूर्यस्य व्याधिमोचनं सर्वपापहरं सारं धनारोग्यकरं परं तं ब्रह्म परमं धाम ज्योतिरूपं सनातनं त्वामहं स्तोतुमिच्छामि भक्तानुग्रहकारकं त्रैलोक्यलोचनं लोकनाथं पापविमोचनं तपसां फलदातारं दुःखदं पापिनां सदा कर्मानुरूपफलदं कर्मबीजं दयानिधिं कर्मरूपं क्रियारूपमरूपं कर्मबीजकं ब्रह्मविष्णुमहेशानामंशं च त्रिगुणात्मकं व्याधिदं व्याधिहन्तारं शोकमोहभयापहं सुखदं मोक्षदं सारं भक्तिदं सर्वकामदं सर्वेश्वरं सर्वरूपं साक्षिणं सर्वकर्मणाम् प्रत्यक्षं सर्वलोकानामप्रत्यक्षं मनोहरं शश्वद्रसहरं पाश्चाद्रसदं सर्वसिद्धिदं सिद्धिस्वरूपं सिद्धेशं सिद्धानां परमं गुरुं स्तवराजमिदं प्रोक्तं गुह्याद्गुह्यतरं परं त्रिसन्ध्यं यः पठेन्नित्यं व्याधिभ्यः स प्रमुच्यते आद्यं कुष्ठं च दारिद्र्यं रोगः शोको भयं कलिः तस्य नश्यति विश्वेश श्रीसूर्यकृपया ध्रुवं महाकुष्ठी च गलितो चक्षुर्हीनो महाव्रणी यक्ष्मग्रस्तो महाशूली नानाव्याधियुतोऽपि वा मासं कृत्वा हविष्यान्नं श्रुत्वा मुच्यते ध्रुवं स्नानं च सर्वतीर्थानां लभते नात्र संशयः इति श्री ब्रह्मवैवर्ते महापुराणे गणपतिखण्डे 19विंशोऽध्याये ब्रह्मकृत श्री सूर्यस्तवराजम्।